प्रियशिष्याः सर्वे आगताः किम्? आं गुरो, वयं सर्वेऽपि आगताः। समीचीनम्। अद्य अनध्ययनम् अस्ति, भवतां पाठः नास्ति। सत्यं वा? आम्, परन्तु अन्यदेकं कार्यं सूचयामि। किं तद् गुरो? वदामि, सावधानं शृण्वन्तु। पार्श्वस्थे ग्रामे अद्य रथोत्सवः प्रचलति। भवन्तः सर्वे तत्र गत्वा रथोत्सवं दृष्ट्वा सायङ्काले प्रत्यागच्छन्तु। अहो भाग्यं, महान् सन्तोषः। वयं सर्वे इदानीमेव गच्छामः। आम् आम्, गच्छामः। परन्तु बहु जागरूकतया गन्तव्यम्, यतः अहं भवतां बुद्धिमत्तां जानामि। वयं बहु जागरूकाः भवामः गुरो। आं गुरो, चिन्तां मा करोतु। भवतु, सर्वे मिलित्वा एव गच्छन्तु। तथैव अस्तु गुरो। तथापि एतेषां मन्दमतीनां विषये इतोपि मम विश्वासः नास्ति। अतः एवं करोमि, सर्वे पङ्क्तिरूपेण तिष्ठन्तु। एकं, द्वे, त्रीणि, चत्वारि, पञ्च, षट्, सप्त, अष्ट, नव। पश्यन्तु, भवन्तः 9 जनाः सन्ति। मध्ये मध्ये परिशीलयन्तु, सर्वे आगताः वा, कोऽपि च्युतः वा इति। अवश्यं परिशीलयामः गुरो, वयं गच्छामः। शुभं भवतु। भोः, सर्वे शीघ्रम् आगच्छन्तु, नो चेत् विलम्बः भवति। आगताः भोः, आगताः। वयं सर्वेपि स्मः किल? आं स्मः, कः संशयः? परन्तु मित्राणि, वयम् इदानीमेव एकं नदीं तीर्त्वा अग्रे आगतवन्तः। तत्र सर्वेपि नदीं तीर्णवन्तः वा इति मम संशयः। सत्यं भोः, मम अपि स एव संशयः। तर्हि संशयनिवारणाय किं करणीयं? गुरुः उक्तवान् अस्ति किल, मध्ये मध्ये सर्वे सन्ति वा इति परिशीलयन्तु इति। सत्यं, 9 जनाः अपि स्मः वा इति इदानीमेव परिशीलयामः। मित्राणि, भवन्तः सर्वे पङ्क्तिरूपेण तिष्ठन्तु, अहं गणयामि। इदानीं गणयामि। 1, 2, 3, 4, 5, 6, 7, 8, 9 कुत्र? किं भोः, वयम् 8 जनाः एवं स्मः किल, 9 कुत्र गतः? सः नद्यां गतवान् स्यात्। इदानीं किं कुर्मः? आचार्यं किं वदामः? मित्राणि, चिन्तां मा कुर्वन्तु, पुनरेकवारं गणयामः। इदानीम् अहं गणयामि। अहं सम्यक् गणयामि भोः, भवान् तिष्ठतु। 1, 2, 3, 4, 5, 6, 7, 8, 9। सत्यमेव खलु, 8 जनाः एव सन्ति। तर्हि 9मः निश्चयेन नद्याम् एव गतवान्। अत्रैव स्यात्। सम्यक् पश्यन्तु मित्राणि। हे मित्रा, अस्मान् त्यक्त्वा गतवान् वा? मित्र, मा रोदितु, वयं मिलित्वा तम् अन्विष्यामः। भोः, कः कोलाहलः? का समस्या भवताम्? भोः, गुरोः आदेशानुगुणं वयं 9 जनाः रथोत्सवं द्रष्टुं प्रस्थिताः। इदानीं पश्यामः, 8 जनाः एव स्मः। हा हन्ता!
कथम् एवं वदति एषः? भोः सर्वे सन्ति खलु? नहि नहि पश्यतु, अहमेव गणयित्वा दर्शयामि। 1 2 3 4 5 6 7 8। पश्यतु, 8 जनाः एव स्मः, 9 नास्ति। मित्र, यस्य नवमस्य अन्वेषणं भवान् कुर्वन् अस्ति सः भवानेव। अहो, मित्राणि, एष एव लोकस्य व्यवहारः। एवमेव वयम् आत्मनः अन्वेषणं कुर्वन्तः भवामः। हस्तः, पादः, नेत्रम्, अङ्गुली इत्यादिषु आत्मा कः इति अन्विष्यामः, परन्तु न जानीमः यत् अहम् एव आत्मा इति। धन्यवादाः। अस्मिन् नाटके भागं गृहीतवन्तः बालाः समन्युः, मान्विकः, परीक्षितः, समर्थः, सुचितः, विष्णुतीर्थः, नन्वितः, प्रद्युम्नः, जयन्तः, प्रधानः, हर्षवर्धनः च। धन्यवादः छात्राः। नाटकस्य निर्देशनं कृतवती अस्ति चेतना भगिनी। धन्यवादः।